श्रीवत्सं मणिकौस्तुभं च मुकुटं केयूरमुद्राङ्कितं बिभ्राणौ वरदं चतुर्भुजधरं पीताम्बरोद्भासितं मेघश्यामतनुं प्रसन्नवदनं फुल्लारविन्देक्षणं ध्यायेद्व्यङ्कटनायकौ हरिरमाधीशं सुरैर्वन्दितम्। श्रीवेङ्कटेशाय नमः। श्रीवेदव्यासाय नमः। श्रीमध्वगुरुभ्यो नमः। श्रीजयतीर्थप्रभृतिगुरुभ्यो नमः। अथ श्रीवेङ्कटेशसहस्रनामस्तोत्रम्। श्रीवसिष्ठ उवाच। भगवन् केन विधिना नामभिर्वेङ्कटेश्वरं पूजयामास तं देवं ब्रह्मा तु कमलैः शुभैः। शृणोमि तानि नामानि गुणयोगपराणि किं मुख्यवृत्तीनि किं ब्रूहि लक्षकाणि कथं परे। नारद उवाच। नामान्यनन्तानि हरेर्गुणयोगानि कानिचित् मुख्यवाचिनि चान्यानि लक्षकाणि पराणि। एवमाद्यैः सर्वशब्दैरेको ज्ञेयः परः पुमान्। आदिमध्यान्तरहितस्वव्यक्तानन्तरूपधृक् चन्द्रार्कवह्निवाय्वाद्याग्रहादिष्टं नभो दिशः। अन्वयव्यतिरेकाभ्यां सन्त्यसन्ति च यन्मते तस्य देवस्य नाम्ना हि पारं गन्तुं तु कः क्षमः। अथ श्रीवेङ्कटेशस्य स्वाभिधानानि कानिचित् ब्रह्मगीतानि पुण्यानि तानि वक्ष्यामि सुव्रत। यदुच्चारणमात्रेण विमुक्ताघः परं व्रजेत्। वेङ्कटेशस्य नाम्नान्तु सहस्रस्य ऋषिर्विधिः। छन्दोऽनुष्टुप् तथा देवश्रीवत्साङ्को रमा विभुः। बीजभूतस्तथोङ्कारो ब्रह्मा शक्तिश्च कीलकम्। ॐ नमो वेङ्कटेशाय मन्त्रोऽयमिति कथ्यते। ब्रह्माण्डगर्भः कवचम् अस्त्रं चक्रगदाधरः। योगोऽभीष्टप्रसिद्ध्यर्थं हृदयं सामगायनः। वेङ्कटेशो विरूपाक्ष इति ध्यानं जगत्प्रभोः। अस्य श्रीवेङ्कटेशसहस्रनामस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, श्रीवत्साङ्को रमा विभुर्देवता, ओंकारो बीजं, ब्रह्मा शक्तिः, ब्रह्मकीलकं, ब्रह्माण्डगर्भ इति कवचं, गदाधर इत्यस्त्रं, सामगायन इति हृदयं, ॐ नमो वेङ्कटेशाय इति परमो मन्त्रः। सर्वाभीष्टप्रसिद्ध्यर्थं श्रीवेङ्कटेशसहस्रनामस्तोत्रजपे विनियोगः। प्रणवेनाङ्गन्यासः। अथ ध्यानम्। वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः। विश्वसृङ् विश्वसंहर्ता विश्वप्राणो विराट् प्रभुः इति ध्यानम्। ॐ वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः। विश्वसृङ् विश्वसंहर्ता विश्वप्राणो विराट् प्रभुः। शेषाद्रिनिलयो शेष भक्तदुःखप्रणाशनः। शेषभृत्यशेषशायी विशेषज्ञो विभुस्वभूः। विष्णुर्जिष्णुश्च वर्धिष्णु हृत्सविष्णुः सहिष्णुकः। भ्राजिष्णुश्च ग्रसिष्णुश्च वर्तिष्णुश्च भरिष्णुकः। कालयन्ता कालगोप्ता कालः कालान्तकोऽखिलः। कालगम्यः कालकण्ठः कालकालः कलेश्वरः। शम्भुः स्वयम्भुरम्भोजनाभिस्तम्भितवारिधिः। अम्भोधिनन्दिनी जानिः शोणाम्भोजपदप्रभः। कम्बुग्रीवः शम्बरारीरूपः शम्बरभक्षणः। बिम्बधरो बिम्बरूपी प्रतिबिम्बक्रियातिगः। गुणवान् गुणगम्यश्च गुणातीतो गुणप्रियः। दुर्गुध्वंसकृत्सत्त्वगुणभृद्गुणभासकः। परेशः परमात्मा च परं ज्योतिः परागतिः। परं पदं यद्वासः पारम्पर्यशुभप्रदः। ब्रह्माण्डगर्भः कवचम् अस्त्रं चक्रगदाधरः। ब्रह्मभृत्यौ ब्रह्मवादी ब्रह्मचर्यपरायणः। सत्यव्रतार्थसन्तृप्तः सत्यरूपी झषाङ्गवान्। शङ्खप्राणापहारी च कच्छपोह्यब्धिसञ्चरः। देवासुरस्तुतिस्तुत्यः पतन्मन्दरधारकः। धन्वन्तरिः कृपापाङ्गः पयोनिधिविमन्थकः। अमृतोऽमृतसन्धाता नरनारायणी वपुः। हरमोहकमायावी रक्षः सन्दोहभञ्जनः। हिरण्याक्षविदारी च यज्ञो यज्ञविभावनः। यज्ञेशो भूसमुद्धर्ता लीलाक्रोडः प्रतापवान्। दण्डकासुरविध्वंसी वक्रदौष्ट्रक्षमाधवः। गन्धर्वशापहरणः पुण्यगन्धो विचक्षणः। करालवक्रः सोमार्कनेत्रषड्गुणवैभवः। श्वेतघोणो घूर्णितभ्रुर्घर्घरध्वनिविभ्रमः। द्राघ्रीष्ठो नीलकेशी च जाग्रदम्बुजलोचनः। घृणावान् घृणिसन्दोहो महाकालाग्निदीधिति। ज्वालाकरालवदनो महोल्काकुलवीक्षणः। सटाविभिन्नमेघौघो दौष्ट्रारुग्व्याप्तदिक्तटः। सम्मुखाकृष्टभुवनो निःश्वासौ व्याप्तविश्वनट्। अन्तर्भ्रमज्जगद्गर्भोऽनन्तब्रह्मकपालभृत्। उग्रो वीरो महाविष्णुर्ज्वलनः सर्वतोमुखः। नृसिंहो भीषणो भद्रो मृत्युमृत्युः सनातनः। सभास्तम्भोद्भवो भीमः शिरोदारी महेश्वरः। द्वादशादित्यचूडालः कल्पधामक्षपाछविः। हिरण्यकोरस्थलभिन्नखसिंहमुखो महान्। प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः। ब्रह्मरुद्रादिसंसेव्यः सिद्धसाध्यप्रपूजितः। लक्ष्मीनृसिंहो देवेशो ज्वालासिंहोऽन्त्रमालिकः। खड्गी खेटी महेश्वासी कपाली मुसलीहली। पाशिशूली महाबाहुर्ज्वरघ्नो रोगलुण्ठनः। मौञ्जियुक्छत्रिको दण्डी कृष्णाजिनधरो बटुः। अधीतवेदो वेदान्तोद्धारको ब्रह्मवेषकः। अशून्यशयनप्रीत आदितेयो नघो हरिः। सम्पद्दः सामवेदश्च बलिवेश्मप्रपूजितः। बलिक्षालितपादाब्जो विन्ध्यावलिविमानितः। त्रिपादभूमिस्वीकर्ता विश्वरूपप्रदर्शकः। दीर्घस्त्रीविक्रमस्वाङ्घ्रिनखभिन्नाण्डखर्परः। तापज्जातवाहिनी धारा पवित्रितजगत्त्रयः। विधिसम्मानितः पुण्यो दत्ययोद्धा जयोर्जितः। सुरराज्यप्रदः शुक्रं मदहृत्सु जगत्पिता। जामदग्न्यः कुठारी च कार्तवीर्यविदारणः। रेणुकाकण्ठहरणो दुष्टक्षत्रियघातकः। वर्चस्वी दानशीलश्च धनुष्मान् बहुवित्तमः। अत्यदग्रः समग्रश्च न्यग्रोधो दुष्टनिग्रहः। रविवंशसमुद्भूतो राघवो भरताग्रजः। कौसल्यातनयो रामो विश्वामित्रप्रियङ्करः। ताटकारिः सुबाहुघ्नो बलातिबलमन्त्रवान्। अहल्याशापविच्छेदी प्रविष्टजनकालयः। स्वयंवरसभासभ्यो शिवचापप्रभञ्जनः। जानकीपरिणेता च जनकाधीशसम्भ्रमः। जमदग्नितनूजात योधा योधाधिपाग्रणीः। पितृवाक्यप्रतिपालस्य त्यक्तराज्यः स लक्ष्मणः। ससीतश्चित्रकूटस्थो भरताहितराज्यकः। काकदर्पप्रहर्ता च दण्डकारण्यवासकः। पञ्चवट्यां विहारी च स्वधर्मपरिपोषकः। विराधः अगस्त्यमुख्यमुनिसम्मानितः पुमान्। चण्डचापधरः खड्गधरश्चाक्षयसायकः। खरान्तको दूषणारिस्त्रिशिरस्करिपूर्वृषः। ततः शूर्पणखानासाच्छेत्ता वल्कलधारकः। जटावान् पर्णशालास्थो मारीचघ्नो बलोत्कटः। पक्षिराटूकृतसंवादो रवितेजा महाबलः। शबर्यानीतफलभुग् हनुमत्परितोषकः। सुग्रीवाभयदौ दैत्यकायक्षपणभासुरः। सप्ततालसमाघ्नाता बालिहृत्कपिसम्मतः। वायुसूनुन्कृतासेवस्त्यक्तपम्पः कुशासनः। उदन्वत्तीरगः शूरो विभीषणवरप्रदः। सेतुकृद्दैत्यः प्राप्त लङ्को लङ्कारवान् स्वयम्। अतिकायबलोत्सारी कुम्भकर्णविमर्दनः। दशकण्ठशिरः खण्डी जाम्बवत्प्रमुखानतः। जानकीशः सुराध्यक्षो साकेतेशः पुरातनः। पुण्यश्लोको वेदवेद्यः स्वामितीर्थनिवासकः। लक्ष्मीसरः केलिलोलो लक्ष्मीशो लोकरक्षणः। देवकीगर्भसम्भूतो यशोदाक्षणलालितः। वासुदेवकृतस्तोत्रो नन्दगोपमनोहरः। चतुर्भुजः कोमलाङ्गो गदावान्नीलकुन्तलः। पूतना प्राणहृत्कर्ता तृणावर्तासुराशनिः। गर्गारोपितनामाङ्को वासुदेवो ह्यधोक्षजः। गोपिकास्तन्यपानी च बलभद्रानुजोच्युतः। व्याघ्राङ्गुलिजभूषश्च वत्सजिद्वत्सबन्धनः। क्षीरसाराशनः कृष्णो दधिभाण्डप्रभेदकः। नवनीतापहर्ता च नीलनारदभासुरः। आभीरवैश्यजातीय विलोमैर्लालिताननः। मातृदर्शितविश्वासो हृयुलूखलनिबन्धनः। नलकूबरशापान्तो गोधूलीछुरितालकः। गोसङ्घरक्षकश्रीशो वृन्दारण्यविहारणः। वत्सान्तकोबकद्वेषी दैत्याम्बुदमहानिलः। महाजगरचण्डाग्निः शकटप्राणसङ्कटः। इन्द्रसेव्यः पुण्यगात्र खरजिच्चण्डदीधितिः। तालपक्वफलाशी च कालीयफणिदर्पः। नागपत्नीस्तुतिप्रीतः प्रलम्बासुरखण्डनः। दावाग्निभयसंहारी फलहारी गदाग्रजः। गोपाङ्गनाचेलचोरः पाथो लीलाविचक्षणः। वंशगानप्रवीणश्च गोपीहस्ताम्बुजार्चितः। मुनिपत्न्याहृताहारो मुनिश्रेष्ठो मुनिप्रियः। गोवर्धनाद्रिसन्धर्ता सङ्क्रन्दनतमोपहः। सदुद्यानविलासश्च रासक्रीडापरायणः। तरुणभ्यर्चितो गोपी प्रार्थितः पुरुषोत्तमः। अक्रूरस्तुतिसम्प्रीतः कुब्जायौवनदायकः। मुष्टिकोरः प्रहारी च चाणूरोदरदारणः। मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचनः। मत्तमातङ्गपञ्चास्यः कंसग्रीवानिकृन्तनः। उग्रसेन प्रतिष्ठाता रत्नसिंहासने स्थितः। कालनाम बलिद्वेषी मुचुकुन्दवरप्रदः। शाल्वसेवितदुर्धर्ष राजस्मयनिवारणः। रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवः। प्रद्युम्नजनकः कामः प्रद्युम्नो द्वारकापतिः। मणिहर्ता महामायो जाम्बवत्कृतसङ्गरः। जाम्बूनदाम्बरधरो गम्यो जाम्बवती विभुः। सत्राजिन्मानसोल्लासी सत्याजानिःशुभावहः। शतधन्वहरः सिद्धः पाण्डवप्रियकोत्सुकः। कालिन्दी प्रार्थिता राम केलीकुञ्जावतसङ्कः। मन्दारसुमनो भास्वान् शचीशाभीष्टदायकः। भद्राप्रियः सुभद्राया भ्राता नाग्नजिती विभुः। किरीटीकुण्डलाकल्पः कल्पपल्लवलालितः। भैष्मीप्रणयभाषावान् मित्रविन्दाधिपो भयः। स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणादत्तमानसः। प्राग्ज्योतिषाधिपोत्पाटी तत्सैन्यान्तकरो दृढः। भूमिस्तुतो भूरिभोगो भूषणाम्बरसंयुतः। बहुरामाकृताह्लादो गन्धमाल्यानुलेपनः। नारदादृष्टचिरितो देवेशो विश्वराड्गुरुः। बाणबाहुविरामश्च तापज्वरविनाशनः। उषाधर्षयिताव्यक्तः शिववाक्तुष्टमानसः। माहेशज्वरसंस्तुत्यः शीतज्वरभयान्तकः। मृगराजोद्धारकश्च पौण्ड्रकादिवधोद्यतः। विविधारिच्छलोद्विग्नो ब्राह्मणेषु दयापरः। जरासन्धबकद्वेषी केशिदैत्यभयङ्करः। चक्रीचैद्यान्तकः सभ्यो राजबन्धविपाटकः। राजसूयहविर्भोक्ता स्त्रिग्धाङ्गः शुभलक्षणः। धानाभक्षणमं प्रीतः कुचैलाभीष्टदः पुमान्। सर्वारिगणगम्भीरो द्रौपदीमानरक्षकः। भीष्मध्यातो भक्तवश्यो भीमपूज्यो दयानिधिः। दन्तवक्त्रशिरच्छेदी कृष्णः कृष्णसखस्वराट्। वैजयन्ती प्रमोदी च बर्हिबर्हविभूषणः। पाण्डुकौरवसन्धानकारी दुःशासनान्तकः। बुद्धो विशुद्धः सर्वज्ञः क्रतुहिंसाविनिन्दकः। त्रिपुरारिर्मानहर्ता सर्वावस्थाविकारवान्। निर्विकारो निर्ममश्च निराभासो निरामयः। जगन्मोहकधर्मा च दिग्वस्त्रो दिक्पतीश्वरः। कल्कीम्लेच्छप्रहर्ता च दुष्टनिग्रहकारकः। धर्मप्रतिष्ठाकारी च चातुर्वर्ण्यविभागकृत्। युगान्तको युगक्रान्तो युगकृत्यप्रभासकः। कामादिः कामचारी च निष्कामः कामितार्थदः। भर्गो वरेण्यः सौशान्तः शार्ङ्गी वैकुण्ठमन्दिरः। हयग्रीवः कैठभः ग्राहः गजरक्षकः। सच्चित्तः संशयच्छेता सताञ्चित्तसमुन्नतिः। कपर्दी कामरूपोऽपि कलाकाष्ठास्मृतिर्धृतिः। अनादिरप्रधानौजः प्रधानः सन्निरूपकः। निर्लेपो निःस्पृहो सङ्गो निर्भयो नीतिपारगः। निष्क्रियो निष्प्रियः शान्तो निष्प्रपञ्चो निधिर्नयः। कर्माकर्मी विकर्मी च कर्मेप्सुः कर्मभावनः। कर्मभुक् कर्मफलदः कर्मेशः कर्मनिग्रहः। नरो नारायणो दत्तः कपिलः कामदः शुचिः। जप्ता तप्ता क्षमावांश्च गन्ता नेता लयो गतिः। शिष्टो द्रष्टा रिपुद्वेष्टा सेष्टा वेष्टा महानटः। रोद्धा बोद्धा महायोद्धा श्रद्धावान् सम्पदः शुभः। मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत्परमन्त्रहृत्। मन्त्रभुग्मन्त्रफलदो मन्त्रेशो मन्त्रविग्रहः। मन्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः। स्थितधिस्थितविज्ञानस्थितप्रज्ञस्थितासनः। स्थितयोगस्थिताहारस्थितमार्गस्थितागमः। निःश्रेयसो निरीहोऽग्निर्निरवद्यो निरञ्जनः। निर्वैरो निरहङ्कारो निर्दम्भो निरसूयकः। अनन्तोऽनन्तबाहुरुरनन्ताङ्घ्रिरनन्तकृत्। अनन्तवक्त्रोऽनन्ताङ्गोऽनन्तरूपो ह्यनन्तभृत्। ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वमूर्ध्वोर्ध्वशाखिकः। ऊर्ध्वमूलोर्ध्वरक्षी च ऊर्ध्वज्वालो निराकुलः। बीजं बीजप्रदो नित्यो निधानं निष्कृतिः कृती। महानणीयान् गरिमा सुषमा चित्रमालिकः। नभश्चैव नभस्वांश्च ज्योतिरापो महीदिशः। आभूर्विभुः प्रभुः शम्भुर्महीयान् भूर्भुवाकृतिः। महानन्दो महाशूरो महाराशिर्महोत्सवः। महाक्रोधो महाज्वालो महाशान्तो महागुणः। सत्यव्रतः सत्यपरः सत्यसङ्घः सदागतिः। सत्येशः सत्यसङ्कल्पः सत्यचारित्रलक्षणः। अन्तश्चरोऽन्तरात्मा च परमात्मा चिदात्मकः। रोचनो रोचमानश्च साक्षी शौरिर्जनार्दनः। मुकुन्दो नन्दनिष्पन्दः स्वर्णबिन्दुः पुरन्दरः। अरिन्दमः समन्दश्च कुन्दमन्दारवैभवः। स्यन्दनारूढचण्डाङ्गो गजस्कन्धोढनन्दनः। अनसूयानन्दनोत्री गोत्रानन्दः सुकुन्दवान्। शङ्खवान् पङ्कजकरो कुङ्कुमाङ्को जयः कुशः। अम्भोजमकरन्दाढ्यो निष्पङ्को गुरुपङ्किलः। इन्द्रश्चन्द्ररथश्चन्द्रो निश्चन्द्रो रुद्रवासकः। उपेन्द्रः सान्द्रराज्याङ्गो वागीन्द्रश्चन्द्रलेपनः। प्रत्यक्पराक्परन्धाम परमार्थः परावरः। अपारवाक्पारगामी पारावारः परात्परः। सहस्वानर्थदाता च सहनः साहसी जयी। तेजस्वी वायुविशिखी तपस्वी तापसोत्तमः। ऐश्वर्यो भूतिधृग्भूतिरैश्वर्याङ्गकलापकः। अम्भोधिशायि भगवांस्तत्त्वज्ञज्ञानपारगः। महायोगी महाधीरो महाभोगी महाप्रभुः। महावीरो महातुष्टिर्महापुष्टिर्महागुणः। महादेवो महाबाहुर्महाधर्मो महेश्वरः। समीपस्थो दूरगामी स्वयो निर्यो निरर्गलः। नगो नगधरो नागो नागेशो नागपालकः। हिरण्मयस्वर्णरेता हिरण्यार्चिर्हिरण्यदः। गुणागण्यः शरण्यश्च पुण्यकीर्तिः पुराणगः। जन्यभिर्जन्यसन्नद्धः पाञ्चजन्यभुजो वशी। दौर्जन्यभङ्गः पर्जन्यः सौजन्यनिलयो लयः। जलधरान्तको भस्म दैत्यनाशी महामनाः। श्रेष्ठो द्रढिष्ठो वर्षिष्ठो गरिष्ठो गरुडध्वजः। ज्येष्ठो यविष्ठो वासिष्ठो द्राघीयान् प्रणवः पणः। सम्प्रदायकरस्वामी स्वदेशो माधवो मधुः। निर्निमेषो विधिर्वेधा बलवान् जीवनं बली। श्रुतश्रोता विकर्ता च भ्राता नेता समो समः। होता पोता महावक्ता रन्ता मन्ता खलान्तकः। दाता ग्राहयिता माता नियन्तानन्तवैभवः। गोप्ता गोपायिता हन्ता धर्मजागरिता माधवः। कर्ता क्षेत्रकरः क्षेत्रक्रियः क्षेत्रज्ञ आत्मवान्। क्षेत्री क्षेत्रहरः क्षेत्रपदः क्षेत्रकरो मरुत्। भुक्तिप्रदो मुक्तिदायी शक्तिदो युक्तिदायकः। शक्तियुक्मौक्तिकस्रग्वी मुक्त आम्नाय सूक्तिगः। धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः। महाधनो महामानी दुर्योधनविमाननः। रत्नाकरो रत्नसेवी रत्नगर्भाधरः शुचिः। रत्नसानुनिधिर्मौली रत्नभारत्नकङ्कणः। अन्तर्लक्षोऽन्तरध्यानी ह्यन्तर्ध्येयो जितासनः। अन्तरङ्गदयावांश्च अन्तर्मायामहार्णवः। सरसी सिद्धिरसिकः सिद्धिसिद्धः सदा गतिः। आयुप्रदो महायुष्मानर्चिष्मानोषधीपतिः। अष्टश्रीरष्टभोगेष्टः ककुदोऽग्निसमो व्रती। अपटश्च सुवर्णाभो तद् अष्टमूर्तिस्त्रिमूर्तिमान्। अस्वप्नस्वप्नगस्वप्नः सुस्वप्नफलदायकः। दुःस्वप्नध्वंसको ध्वस्त दुर्निर्मित्तः शिवङ्करः। सुवर्णवर्णसम्भाव्यो वर्णितो वर्णवन्मुखः। सुवर्णमुखरीतीरशिवध्यातपदाम्बुजः। दाक्षायणी वर्णिताङ्गो दुर्वासो दृष्टिगोचरः। अम्बरीशव्रतप्रीतो महाकैतवभञ्जनः। महाभिचारिकध्वंसी कालसर्पभयान्तकः। सन्दृश्य हेमाब्जासरस्नायि श्रीमन्त्रभावितः। श्रीप्रदत्ताम्बुजस्रग्वी श्रीकेलिश्रीनिधिर्भवः। सन्तृप्ततर्पितस्तीर्था स्नातसौख्यप्रदर्शकः। अगस्त्यस्तुतिसन्दृष्टो दर्शिताव्यक्तभावनः। कपिलार्चिः कपिलवासस्तुस्ताघविपाटनः। वृषाकपिकपिस्वामी मनोऽन्तस्थितविग्रहः। वह्निप्रियोर्ध्वसङ्गी श्रीर्जनलोकविधायकः। वह्निप्रभो वह्नितेजाशुभाभीष्टप्रदो यमी। वरुणक्षेत्रनिलयो वरुणो वरुणार्चितः। वायुर्वायुकृतस्थानो वायुगो वायुसम्भृतः। यमान्तकाभिजननो यमलोकनिवारणः। अग्रगण्यो नियमिनां संयमी यमभावितः। इन्द्रोद्यानसमीपस्थ इन्द्रदृग्विषयः पृथुः। पक्षिराट्सरसीवासो ह्यक्षयो विधिलोककृत्। स्वामी तीर्थकृतावासस्वामिधेयो ह्यधोक्षजः। वराहाभीष्टतीर्थाब्धिसेविताङ्घ्रिसरोरुहः। पाण्डुतीर्थाभिषिक्तश्च युधिष्ठिरवरप्रदः। भीमान्तःकरणारूढः श्वेतवाहनसख्यवान्। नकुलाभयदो माद्री सह देवाभिवन्दितः। कृष्णाशपथसन्धाता कुन्तिस्तुतिरतोदमी। नारदीयमहातीर्थनित्यकर्मपरायणः। दर्शिताव्यक्तरूपश्च वीणागानप्रमोदितः। षट्कोटितीर्थचर्यावान् देवतीर्थकृतश्रमः। बिल्वामलजलस्नायी सरस्वत्यम्बुशोभितः। तुम्बुरूदकसंस्पर्शी जनचित्ततमोपहः। मत्स्यवामनकूर्मादितीर्थराजपरागभृत्। चक्रध्येयपदाम्भोजः शङ्खपूजितपादुकः। रामतीर्थविहारी च बलभद्रप्रतिष्ठितः। जमदग्निसरित्तीर्थजलसेचनतर्पितः। पापापहारिकीलालसुस्नाताघविनाशनः। नभोगङ्गाभिषिक्तश्च नागतीर्थाभिषेकवान्। कुमारधारातीर्थस्थो बटुवेषः सुमेखली। वृद्धस्य सौकुमार्यत्वप्रदः सौन्दर्यवान् सुखी। प्रियंवदो महाकुक्षीरिक्ष्वाकुगमनो महान्। नीलगोक्षीरधाराभूर्वराहाचलनायकः। भरद्वाजप्रतिष्ठाता बृहस्पतिविभावितः। अञ्जनाकृतपूजावान् आञ्जनेयकरार्चितः। अञ्जनाद्रिनिवासश्च मुञ्जकेशः पुरन्दरः। किन्नरद्वयसम्बन्धबन्धमोक्षप्रदो मुनिः। वैशाखः सामगारम्भः शुकज्ञेयो वृषो बली। द्वेषिकाय प्रभेत्ता च क्रीडनाचारसम्भ्रमः। सौवर्चलेयविन्यस्तराज्यो नारायणः प्रियः। दुर्मेधभञ्जकप्राज्ञो ब्रह्मोत्सवरतः कविः। भद्रासुरशिरश्छेत्ता भद्रक्षेत्री सुभद्रवान्। मृगयाक्षीणसन्नाहः शङ्खराजन्यतुष्टिद। स्थाणुस्थो वैनतेयान्तर्भावितो ह्यशरीरवान्। भोगीन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः। सहस्रार्कच्छटाभास्वद्विमानान्तस्थितो ग्रणीः। विश्वक्सेनकृतस्तोत्रः सनन्दनपरिवृतः। जाह्नव्यादिनदीसेव्यः सुरेशाद्यभिवन्दितः। सुराङ्गनानृत्यपरो गन्धर्वोद्गायनप्रियः। राकेन्दुसङ्काशनखः कोमलाङ्घ्रिसरोरुहः। कच्छपप्रपदः कन्दुगुल्फकस्वच्छकूपकः। मेदुरस्वर्णवस्त्राढ्यकटिदेशः सुमेखलः। प्रोल्लसच्छुरिकाभास्वत्कटिदेशः शुभङ्करः। अनन्तपद्मजस्थाननाभिर्मौक्तिकमालिकः। मन्दारचम्पकामाली रत्नाभरणसम्भृतः। प्रलम्भयज्ञोपवीतश्चन्द्रश्रीखण्डलेपवान्। वरदोभयदश्चक्री शङ्खी कौस्तुभदीप्तिमान्। श्रीवत्साङ्कितवक्षाश्च लक्ष्मीसम्भृतहृत्तटः। नीलोत्पलनिभाकारशोणाम्भोजसमाननः। कोटिमन्मथलावण्यश्चन्द्रिकास्मितपूरकः। सुधास्रवद्वचशाली कस्तूरीतिलकाङ्कितः। पुण्डरीकेक्षणस्वच्छ मौलिशोभाविराजितः। पद्मस्थः पद्मनाभश्च सोममण्डलगो बुधः। वह्निमण्डलगः सूर्यः सूर्यमण्डलगः प्रभुः। श्रीपतिर्भार्गवीजानिर्विमलाद्यादिसंवृत्तः। जगत्कुटुम्बी जनिता रक्षकः कामितप्रदः। अवस्थात्रयन्ता च विश्वतैजसरूपवान्। ज्ञप्तिज्ञेयो ज्ञानगम्यो ज्ञानातीतः सुरातिगः। ब्रह्माण्डान्तर्बहिर्व्याप्तो वेङ्कटाद्रिर्गदाधरः। वेङ्कटाद्रिर्गदाधर ॐ नम इति। एवं श्रीवेङ्कटेशस्य कीर्तनं परमाद्भुतं। नाम्नां सहस्रं सौश्राव्यं पवित्रं पुण्यवर्धनं। श्रवणात् सर्वदोषघ्नं रोगघ्नं मृत्युनाशनं। दारिद्र्यभेदनं धर्म्यं सर्वैश्वर्यफलप्रदं। कालाहिविषविच्छेदं ज्वरापस्मारभञ्जनं। शत्रुक्षयकरं राजग्रहपीडानिवारणं। ब्रह्मराक्षसकुष्माण्डवेतालभयकण्टकं। विद्याभिलाषी विद्यावान् धनार्थी धनवान् भवेत्। अनन्तकल्पजीवी स्यादायुष्कामो महायशाः। सङ्ग्रामे शत्रुविजयी सभायां प्रतिवादिजित्। दिव्यैर्नामभिरेभिस्तु तुलसीपूजनात् सकृत्। वैकुण्ठवासी भगवत्सदृशो विष्णुसन्निधो। कल्हारपूजनान्मासाद्वितीय इव पक्षिराट्। नीलोत्पलार्चनात् सर्वे राजपूज्यः सदा भवेत्। हृत्संस्थितैर्नामभिस्तु भूयद्दिग्विषयो हरिः। वाञ्छितार्थ तदा दत्त्वा वैकुण्ठं च प्रयच्छति। त्रिसन्ध्ययो जपेन्नित्यं सम्पूज्यं विधिना विभुं। त्रिवारं पञ्चवारं वा प्रत्यहं क्रमशो यमी। मासेन लक्ष्म्या वाप्तिः स्याद्विमासात् स्यान्नरेन्द्रता। त्रिमासान्महदैश्वर्यं ततः सम्भाषणं भवेत्। मार्गभ्रष्टश्च सन्मार्गं गतस्वस्वं स्वकीयकम्। चाञ्चल्यचित्तो चाञ्चल्यं मनस्थं गच्छति ध्रुवम्। न्यूनकर्मप्रपूर्ति च कर्मणां समवाप्नुयात्। आयुरारोग्यम् ऐश्वर्यं ज्ञानं मोक्षं च विन्दति। इति श्रीब्रह्माण्डपुराणे। वसिष्ठनारदसंवादे वेङ्कटाचलमाहात्म्ये वेङ्कटेशसहस्रनामस्तोत्रं सम्पूर्णं। श्रीवेङ्कटेश्वरार्पणमस्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु। शेषाद्री सिंहासनी तुम्ही बैसले हो देवा, इंद्रादी सकल देव करिताती हो सेवा। आरत्या उजळोनी लागताती हो पाया, जय जयकार करीती गिरी वैकुंठराया। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा, तुम्ही त्रैलोक्य राजे व्यंकमी शरण तुम्हा, हरा क्लेश स्वामी माझे। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा। तांडव नृत्य करीती गणाधीश आपण, नारद घेऊन वीणा करी सामगायन। किन्नर वाजे घंटा सप्तसूर साधून, शारदा घेऊन टाळ करी अनुवादन। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा, तुम्ही त्रैलोक्य राजे व्यंकमी शरण तुम्हा, हरा क्लेश स्वामी माझे। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा। आणि मा अष्टसिद्धी वारी ताती चामर, इंद्र हा धरुनी छत्र उभा राहे सामोर। गर्जिताती वेदचारी श्रुतींचाही गजर, अप्सरा नृत्य करीती उभ्या राहोनी सामोर। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा, तुम्ही त्रैलोक्य राजे व्यंकमी शरण तुम्हा, हरा क्लेश स्वामी माझे। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा। रुद्र हा भद्र जेथे यमन्याय विचारी, विरंची वाचता हे पत्र घेवोनी या करी। पिडिया करुनी देती रमा आपुले हो करी, चंद्रमा सूर्य दोन्ही द्वारपाळ हो द्वारी। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा, तुम्ही त्रैलोक्य राजे व्यंकमी शरण तुम्हा, हरा क्लेश स्वामी माझे। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा। ऐसा हा राजसोहळा नित्य होतो वैकुंठी, आनंद थोर थोर देवान समावे चित्ती। धन्य हा जन्म माझा देव देखिला दृष्टी, गोविंद तनय गिरी धन्य धन्य ही सृष्टी। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा, तुम्ही त्रैलोक्य राजे व्यंकमी शरण तुम्हा, हरा क्लेश स्वामी माझे। सुंदरा व्यंकटेशा अहो राजसा व्यंकटेशा। जय जय जगदम्बे श्री अम्बे रेणुके कल्पकदम्बे, जय जय जगदम्बे। अनुपम स्वरूपाची तुझी घाटी, अन्य नसे या सृष्टी, तुझ समरूप दुसरे। परमेष्टी करिता झाला कष्टी शशिरस रस रसला वदन पुटी दिव्य सुलोचन दृष्टी सुवर्ण रत्नांचा शिरिमुगुटी लोपती रवी शशी कोटी गजमुखी तुझ स्तविले हेरंबे मंगल सकलारंभे जय जय जगदंबे। कुंकुमचिरी शोभे मळवटी कस्तुरी तिलक ललाटी नासिक अति सरळ हनुवटी रुचिरामृत रस ओठी समान जणू लवल्या धनुकोटी आकर्ण लोचन भ्रुकुटी शिरीनीट भांगवळी उफराटी कर्नाटकची धाटी भुजंग निळरंगा परिशोभे वेणी पाठीवरी शोभे जय जय जगदंबे। कंकणे कनकाची मनगटी दिव्य मुद्या दश बोटी बाजू बंधन गे बाहुवटी चर्चुनी केशर ऊटी सुगंध पुष्पांचे हारकंठी बहुमोत्यांची दाटी अंगी नवी चोळी जरी काठी पीत पीतांबर तगटी पैंजण पद कमळी अतिशोभे भ्रमर धावती लोभे जय जय जगदंबे। साक्षपतू क्षितिचा तळवटी तूच स्वये जगजेठी ओवाळीन आरती दीपताटी घेऊनी कर संपुष्टी करुणामृत हृदये संकटी पावसी भक्तांसाठी विष्णुदास सदा बहुकष्टी देशील जरी निज भेटी तरी मग काय उणे या लागे धाव पाव अविलंबे जय जय जगदंबे। श्री अंबे रेणुके कल्पकदंबे जय जय जगदंबे। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द। गोविंदा। श्रीनिवासा गोविंदा श्री व्यंकटेशा गोविंदा गोविंदा हरि गोविंदा व्यंकटरमणा गोविंदा। श्रीनिवासा गोविन्द श्री वेङ्कटेश गोविन्द गोविन्द हरि गोविन्द वेङ्कटरमण गोविन्द।